श्रीनारायणहृदयस्तोत्रम् विनियोगः। ॐ अस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गवऋषिः, अनुष्टुप् छन्दः, श्रीनारायणो देवता, श्रीनारायणप्रीत्यर्थं जपे विनियोगः। ध्यानम् उद्यदादिव्यसङ्काशं पीतवाससमुच्यतं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत्। श्रीवेदव्यास उवाच। श्रीमन्नारायणो ज्योतिर् आत्मा नारायणः परः, नारायणं परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः, नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः, नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा, विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाच्छिवः, जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महा, वह्निर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः, नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं, सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः, प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं, नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव, त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं, त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाः समर्पय, न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं, त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने, तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयालूनां त्वमग्रणीः, दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाप्यहं न श्रेष्ठश्चेन्न स्यात् तव दयालुता, आमयो वा न श्रेष्ठश्चेदौषधस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक्, त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगते तले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या च गुरस्त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा, यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदम्। लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत्। तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणहृदं सम्पुटीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हि तत्। लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं। तद्वज्जपादिकं कुर्यात् एतत् सङ्कलितं शुभम्। स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रमुक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपये साधये सुधीः। यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं। भूतप्रेतपिशाचाश्च वेतालान्नाशये सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधये सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं। सर्वदा सर्वथा सत्यं गोपये साधये सुधीः। गोपना साधना लोके धन्यो भवति तत्त्ववेत्। नारायणहृदं नित्यं नारायण नमोऽस्तु ते। श्रीमन्नारायणो ज्योतिर्आत्मा नारायणः परः। नारायणं परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः। नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महा। वह्निर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाः समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकम्। यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रयी। त्वयाप्यहं न श्रेष्ठश्चेन्न स्यात् तव दयालुता आमयो वा न श्रेष्ठश्चेदौषधस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगते तले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या च गुरस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणहृदं सम्पुटीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हितात्। लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यात्। एतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रमुक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपये साधये सुधीः। यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्नाशये सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधये सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपये साधये सुधीः। गोपना साधना लोके धन्यो भवति तत्त्ववेत्। नारायणहृदं नित्यं नारायण नमोऽस्तु ते। श्रीमन्नारायणो ज्योतिर्आत्मा नारायणः परः। नारायणं परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः। नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महा। वह्निर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाः समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने। तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयालूनां त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रयी। त्वयाप्यहं न श्रेष्ठश्चेन्न स्यात् तव दयालुता। आमयो वा न श्रेष्ठश्चेदौषधस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगति तले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या च गुरस्त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा। यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत्। तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं। जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणहृदं सम्पुटीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हि तत्। लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं। तद्वज्जपादिकं कुर्यात् एतत् सङ्कलितं शुभं। स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रमुक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपये साधये सुधीः। यत्रैतत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्नाशये सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधये सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपये साधये सुधीः। गोपना साधना लोके धन्यो भवति तत्त्ववेत्। नारायण हृदं नित्यं नारायण नमोऽस्तु ते। श्रीमन्नारायणो ज्योतिर्आत्मा नारायणः परः। नारायणं परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः। नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महा। वह्निर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाः समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने। तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयालूनां त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाप्यहं न श्रेष्ठश्चेन्न स्यात् तव दयालुता। आमयो वा न श्रेष्ठश्चेदौषधस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगते तले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या च गुरस्त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशक्रेत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणहृदं सम्पुटीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हितात्। लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यात्। एतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रमुक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपये साधये सुधीः। यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्नाशये सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधये सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपये साधये सुधीः। गोपना साधना लोके धन्यो भवति तत्त्ववेत्। नारायणहृदं नित्यं नारायण नमोऽस्तु ते। श्रीमन्नारायणो ज्योतिर्आत्मा नारायणः परः। नारायणं परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः। नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महा। वह्निर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य। मम कामाः समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकम्। यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रयी। त्वयाप्यहं न सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगते तले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या च गुरस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणहृदं सम्पुटीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हितात्। लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यात्। एतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रमुक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपये साधये सुधीः। यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्नाशये सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधये सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपये साधये सुधीः। गोपना साधना लोके धन्यो भवति तत्त्ववेत्। नारायणहृदं नित्यं नारायण नमोऽस्तु ते। श्रीमन्नारायणो ज्योतिर्आत्मा नारायणः परः। नारायणं परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः। नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महा। वह्निर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाः समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने। तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयालूनां त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रयी। त्वयाप्यहं न सृष्टश्चेन्न स्यात् तव दयालुता। आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगते तले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या च गुरस्त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा। यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत्। तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं। जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणहृदं सम्पुटीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हितात्। लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं। तद्वज्जपादिकं कुर्यात् एतत् सङ्कलितं शुभं। स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्र मुक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपये साधये सुधीः। यत्रैतत्पुस्तकं तिष्ठेल् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्नाशये सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधये सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपये साधये सुधीः। गोपना साधना लोके धन्यो भवति तत्त्ववेत्। नारायण हृदं नित्यं नारायण नमोऽस्तु ते। श्रीमन्नारायणो ज्योतिर्आत्मा नारायणः परः। नारायणं परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः। नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा। विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाच्छिवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महा। वह्निर्नारायणः साक्षन् नारायण नमोऽस्तु ते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं। सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं। नानोपासनमार्गाणां भावकृद्भावबोधकः। भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाः समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने। तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयालूनां त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रयी। त्वयाप्यहं न श्रेष्ठश्चेन्न स्यात् तव दयालुता। आमयो वा न श्रेष्ठश्चेदौषधस्य वृथोदयः। पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगते तले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या च गुरस्त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठे शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशक्रेत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत्। पुनर्नारायणहृदं सम्पुटीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हितात्। लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यात्। एतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रमुक्तं ब्रह्मादिकः पुरा। तस्मात् सर्वप्रयत्नेन गोपये साधये सुधीः। यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालान्नाशये सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधये सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपये साधये सुधीः। गोपना साधना लोके धन्यो भवति तत्त्ववेत्। नारायणहृदं नित्यं नारायण नमोऽस्तु ते। इत्यथर्वणरहस्योत्तरभागे नारायणहृदयस्तोत्रम्।